अथ श्री सुविधिनाथजिनस्तुतिः। एकान्तदृष्टि प्रतिषेधितत्वं प्रमाणसिद्धं तदतत्स्वभावं त्वया प्रणीतं सुविधे स्वधाम्ना नैतत्समालीढपदं त्वदन्यैः। तदेव च स्यान्न तदेव च स्यात् तथा प्रतीतेस्तव तत्कथञ्चित्। नात्यन्तमन्यत्वमनन्यता च विधेर्निषेधस्य च शून्यदोषात्। नित्यं तदेवेदमिति प्रतीतेर्न नित्यमन्यत् प्रतिपत्तिसिद्धे। न तद्विरुद्धं बहिरन्तरङ्ग निमित्तनैमित्तिकयोगतस्ते। अनेकमेकं च पदस्य वाच्यं वृक्षा इति प्रत्ययवत्प्रकृत्या आकाङ्क्षिणः स्यादिति वै निपातो गुणानपेक्षे नियमेपवाद। गुणप्रधानार्थमिदं हि वाक्यं जिनस्य ते त्वद्विषतामपथ्यं। ततोऽभिवन्द्यं जगदीश्वराणां ममापि साधोस्तव पादपद्मम्। ममापि साधोस्तव पादपद्मम्। ममापि साधोस्तव पादपद्मम्। ॐ ह्रीं अर्हं मोक्षकल्याणकप्राप्ताय श्री सुविधिनाथजिनेन्द्राय नमः।